Hare Krishna everyone. We are learning the wonderful text by sage Narada, Narada Bhakti Sutra. And we have learned 45 verses. Today we will learn from 46th Sutra onwards. Kaha tarati, Kaha tarati, kaha tarati, kaha tarati, mayam, mayam, yaha, yaha, sangam, sangam, tyajati, tyajati, yaha, yaha, anubhavam, anubhavam, maha anubhavam, maha anubhavam. Maha is in black color, but that is a part of shloka. Sevate, sevate, nirmamaha, nirmamaha, bhavati, bhavati. Translation: who can cross beyond illusion? Who can cross beyond illusion? One who abandons material association, serves the sages, and becomes selfless. So let us prose mode में थोड़ा ब्रेक करके सीखेंगे। पहला कहा तरति, कहा तरति, कहा तरति, कहा तरति, कहा तरति, कहा तरति मायाम, कहा तरति, कहा तरति मायाम, यः संगम त्यजति यः महा अनुभवं सेवते, यः संगम त्यजति महानुभावं सेवते, निर्मम भवति, निर्मम भवति। और थोड़ा जोड़ के सीखेंगे। कहा तरति मायाम, यः संगम त्यजति मायाम। थोड़ा और जोड़ के बोला तो और थोड़ा बहुत जोड़ना चाहिए ना। कह तरति मायाम यह संगम त्यजति, कह तरति मायाम यः संगम त्यजति, यह महा अनुभवं सेवते निर्मम भवति, यः महा अनुभवं सेवते निर्मम भवति। अभी पूरा श्लोक एक बार बोलता हूँ। कह तरति मायाम यह संगम त्यजति यह महानुभवं सेवते निर्मम भवति। कह तरति मायाम संगम त्यजति यः महानुभवं सेवते निर्मम भवति। एक ट्यून में सीखेंगे, वैसा ही थोड़ा ब्रेक करके और बाद में जोड़ेंगे। कह तरति मायाम, कह तरति मायाम, कह तरति मायाम, कह तरति मायाम, यह संगम त्यजति, यः संगम त्यजति, यः संगम त्यजति, यः संगम त्यजति, यः महा अनुभवं सेवते, यः महानुभवं सेवते। अनुभावम ऐसा है, यह महा अनुभावं सेवते, यः महानुभवं सेवते, निर्मम भवति, निर्मम भवति, निर्मम भवति, निर्मम भवति। और थोड़ा जोड़कर सीखेंगे। कह तरति मायाम यह संगम त्यजति, कह तरति मायाम यः संगम त्यजति, कः तरति मायां यः सङ्गं त्यजति। कः तरति सङ्गं त्यजति। यः महा अनुभवां सेवते निर्मम भवति। यः महानुभावं सेवते निर्ममः भवति। यः महा अनुभावं सेवते निर्मम भवति। यः अनुभावं सेवते निर्ममः भवति। இப்போ पूरा श्लोक अच्छी तरह से सुनकर दोहराना, एक ही मीटर में फुल होना चाहिए, बीच में गैप नहीं देना। कः तरति मायां यः संगं त्यजति यः महा अनुभावं सेवते निर्मम भवति। One more time. कः तरति मायां यः संगं त्यजति यः महा अनुभावं सेवते निर्मम भवति। कः तरति मायां यः त्यजति महानुभावं सेवते निर्ममः भवति। Next sutra. यः विविक्त स्थानं सेवते यः बन्धं उन्मूलयति निस्त्रैगुण्यः भवति यः योगक्षेमं त्यजति। ट्रांसलेशन देखेंगे। That person who stays in a secluded place cuts off at the root his attachment to mundane society. नीचे और भी है, दिखते हैं। Becomes free from the influence of the three modes of nature and gives up the hankering for material gain and security. ये भी ब्रेक करके हम प्रोस मोड में सीखेंगे। यः विविक्त स्थानं सेवते यः बन्धम् उन्मूलयति निस्त्रैगुण्यः भवति यः योगक्षेमं त्यजति। और थोड़ा जोड़कर यः विविक्त स्थानं सेवते यः बन्धम् उन्मूलयति यः विविक्त स्थानं सेवते बन्धम् उन्मूलयति। आगे नहीं जाना। निस्त्रैगुण्य भवति यः योगक्षेमं त्यजति। निश्चयगुण्यः भवति योगक्षेमं त्यजति। अभी पूरा श्लोक अच्छी तरह से सुन के दोहराना। यह किधर किधर मैं थोड़ा ब्रेक दे रहा हूँ वो भी नोट करना, ठीक है? तो आप कहाँ आपका नोटबुक पेन में लिख के रखो अगर इधर मार्क नहीं कर सकते। यः विविक्तस्थानं सेवते, यः बन्धम् उन्मूलयति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति। यः विविक्तस्थानं सेवते, निश्चयगुण्यः भवति, योगक्षेमं त्यजति। योगक्षेमं त्यजति। अभी ये ट्यून में बोलेंगे, डिवाइड करके थोड़ा थोड़ा। यः विविक्तस्थानं सेवते, यः विविक्तस्थानं सेवते, यः विविक्तस्थानं सेवते, यः विविक्तस्थानं सेवते, यः बन्धम् उन्मूलयति, यः उन्मूलयति, यः बन्धम् उन्मूलयति, यः लोकबन्धम् उन्मूलयति, निस्त्रैगुण्य भवति, निस्त्रैगुण्य भवति, निस्त्रैगुण्य भवति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति, यः योगक्षेमं त्यजति, यः योगक्षेमं त्यजति, यः योगक्षेमं त्यजति। अभी और थोड़ा जोड़कर सीखेंगे। यः विविक्तस्थानं सेवते, यः बन्धम् उन्मूलयति, लोकबन्धं यः विविक्तस्थानं सेवते। Thank you Lalita माता जी। वो लोक ब्लैक में लिखा है, इसके लिए it is left. हाँ, यः विविक्तस्थानं सेवते, यः लोकबन्धम् उन्मूलयति, यः विविक्तस्थानं लोकबन्धम् उन्मूलयति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति, निस्त्रैगुण्यो भवति, यः योगक्षेमं त्यजति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति। पूरा श्लोक। यः विविक्तस्थानं सेवते, यः लोकबन्धम् उन्मूलयति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति। यः विविक्तस्थानं सेवते, यः लोकबन्धं उन्मूलयति, निस्त्रैगुण्यः भवति, यः योगक्षेमं त्यजति। One more time. यः विविक्तस्थानं सेवते, यः लोकबन्धम् उन्मूलयति, निस्त्रैगुण्य भवति, यः योगक्षेमं त्यजति। यः विविक्तस्थानं सेवते, यः लोकबन्धम् उन्मूलयति, निस्त्रैगुण्यः भवति, यः योगक्षेमं त्यजति। योगक्षेमं त्यजति। Verse 48. यः कर्मफलं त्यजति, कर्माणि संन्यस्यति, ततः निर्द्वन्द्वः भवति। Translation: that person who renounces material duties and their profits, thus transcending duality. अभी हम ठोस मोड में इसे ब्रेक करके सीखेंगे। यह फलम त्यजति, यः कर्मफलं त्यजति, कर्मफलं प्रभु। Prabhuji. I am sorry, same problem. यः कर्म फलम त्यजति, यः कर्मफलं त्यजति, कर्माणि संन्यस्यति, कर्माणि संन्यस्यति, तत निर्द्वन्द्व भवति। ततः निर्द्वन्द्व भवति। अभी और जोड़ के, यः कर्म फलम त्यजति कर्माणि संन्यस्यति, यः कर्मफलं त्यजति, संन्यस्यति। निर्द्वन्द्व भवति। Please be attentive what I am telling. तत निर्द्वन्द्व भवति, ततः निर्द्वन्द्व भवति। अभी पूरा श्लोक बोल रहा हूँ प्रोस मोड में। यः कर्म फलम त्यजति कर्माणि संन्यस्यति तत निर्द्वन्द्व भवति। यः कर्मफलं भवति। ट्यून में सीखेंगे ब्रेक करके। यः कर्म फलम त्यजति, यः यः कर्म फलम त्यजति, कर्माणि संन्यस्यति, संन्यस्यति, कर्माणि संन्यस्यति, संन्यस्यति। तत निर्द्वन्द्व भवति। ततः निर्द्वन्द्व भवति। तत निर्द्वन्द्व भवति। भवति। पूरा श्लोक अभी बोल रहा हूँ, एक ही ब्रेथ में कंप्लीट करना है सब। यः कर्म फलम त्यजति कर्माणि संन्यस्यति तत निर्द्वन्द्व भवति। यः कर्मफलं कर्माणि संन्यस्यति द्वन्द्व भवति। One more time. यः कर्म फलम त्यजति कर्माणि संन्यस्यति तत निर्द्वन्द्व भवति। यः कर्मफलं संन्यस्यति भवति। प्रभु जी ट्रांसलेशन रह गया, प्रभु जी ट्रांसलेशन ये पढ़ा मैंने, पढ़ दिया। I read, आपने देखा नहीं, I read once. तो अभी 46, 47, 48 आज का श्लोक एक बार रिवाइज करता हूँ, ध्यान से सुनिए। कह तरति मायां यः संगम त्यजति यः महा अनुभावं सेवते निर्मम भवति। 47 यः विविक्तस्थानं सेवते यः लोकबन्धम् उन्मूलयति निस्त्रैगुण्य भवति यः योगक्षेमं त्यजति। 48 यः कर्मफलं त्यजति कर्माणि संन्यस्यति तथा निर्द्वन्द्व भवति। Repeat after me. Hare Krishna Hare Krishna. Krishna Hare Krishna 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 Hare Hare Krishna Krishna Hare Hare Ram Hare Ram Hare Ram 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 Hare Hare. Ram.